श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे एकचत्वारिंशः सर्गः। पुष्पकविसर्जनम्। विसृज्य च महाबाहुः रुक्षवानरराक्षसान् भ्रातृभिः सहितो रामः प्रमुमोदसुखं सुखी। अधापराह्नसमये भ्रातृभिः सह राघवः शुश्रावमधुरां वाणीम् अन्तरिक्षात् प्रभाषिताम्। सौम्य राम निरीक्षस्व सौम्येन वदनेन माम् कुबेरभवनात् प्राप्तं विद्धि मां पुष्पकं प्रभो। तव शासनमाज्ञाय गतोऽस्मि भवनं प्रति उपस्थातुं नरश्रेष्ठ स च मां प्रत्यभाषत। निर्जितस्त्वं नरेन्द्रेण राघवेण महात्मना निहत्य युधि दुर्धर्षं रावणं राक्षसेश्वरम्। ममापि परमा प्रीतिः हते तस्मिन् दुरात्मनि रावणे सगणे चैव सपुत्रे सह बान्धवे। स त्वं रामेण लङ्कायां निर्जितः परमात्मना वह सौम्य तमेव त्वम् अहमाज्ञापयामि ते। परमो ह्येष मे कामः यत्त्वं राघवनन्दनम् वहेर्लोकस्य संयानं गच्छस्व विगतज्वरः। सोऽहं शासनमाज्ञाय धनदस्य महात्मनः त्वत्सकाशम् अनुप्राप्तः निर्विशङ्कः प्रतीच्छ माम्। अदृश्यः सर्वभूतानां सर्वेषां धनदाज्ञया चराम्यहं प्रभावेण तवाज्ञां परिपालयन्। एवमुक्तस्तदा रामः पुष्पकेण महाबलः उवाच पुष्पकं दृष्ट्वा विमानं पुनरागतम्। यद्येवं स्वागतं तेस्तु विमानवरपुष्पक आनुकूल्याद्धनेशस्य वृत्तदोषो नो भवेत्। लाजैश्चैव तथा पुष्पैः धूपैश्चैव सुगन्धिभिः पूजयित्वा महाबाहुः राघवः पुष्पकं तदा। गम्यतामिति चोवाच आगच्छत्वं स्मरे यदा सिद्धानां च गतौ सौम्य मा विषादेन योजय। प्रतिघातश्च ते मा भूतु यथेष्टं गच्छतो दिशः। एवमस्विति रामेण पूजयित्वा विसर्जितम् अभिप्रेतां दिशं तस्मात् प्रायात् तत् पुष्पकं तदा। एवमन्तर्हिते तस्मिन् पुष्पके सुकृतात्मनि भरतः प्राञ्जलिर्वाक्यम् उवाच रघुनन्दनम्। विविधात्मनि दृश्यन्ते
त्वयि वीरप्रशासति अमानुषाणां सत्त्वानां व्याहृतानि मुहुर्मुहुः अनामयश्च सत्त्वानां साग्रो मासो गतो ह्ययम् जीर्णानामपि सत्त्वानां मृत्युर्नायाति राघव अरोगप्रसवानार्यः वपुष्मन्तो हि मानवाः हर्षश्चाभ्यधिको राजन् जनस्य पुरवासिनः काले वर्षति पर्जन्यः पातयन्नमृतं पयः वाताश्चापि प्रवान्त्येते स्पर्शयुक्ताः सुखाः शिवाः ईदृशो नश्वरो राजा भवेदिति नरेश्वरः कथयन्ति पुरे राजन् पौरजानपदास्तथा एतावाचः समधुराः भरतेन समीरिताः श्रुत्वा रामो मुदा युक्तः बभूव नृपसत्तमः इति आर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे 41 सर्गः।